समर्पयामि नैवेद्यम्। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ श्रीगङ्गामात्रै नमः। नैवेद्यं निवेदयामि गुग्गिलधूपम्। గుగ్గిలధూపం సమర్పయామి నీరాజనం. భక్తులందరూ కూడా ఎవరి స్థానంలో వాళ్ళు నిల్చోవాలి. नक्षत्रं देवमिन्द्रियं विलमासां विचक्षणं हविरासञ्जुहोतना यस्य भान्ति रश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः सदत्तिकाभिरभिसंवसानः अग्निर्नो देवस्व विवेदधातु। ॐ श्री गंगामात्रे नमः। नक्षत्रहारतिं समर्पयामि। जय भक्तवत्सला गोविन्द गोविन्द। हर नमः पार्वती पतये हर हर महादेव हर। भक्तुలందరూ కూర్చోవాలి. सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः। ॐ अघोरेभ्यो घोरेभ्यो घोरघोरकरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ तत्पुरुष
पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। ॐ श्री गंगामात्रे नमः। नागहारतिं समर्पयामि। जय भक्तवत्सला गोविन्द गोविन्द। हर नमः पार्वतीपतये हर हर महा